मेड़ोतोरादश केशीवतः व्योमोस्रवतः च यत्नेषु सर्वेषु अपिनावकेशी केशी सभे जेशि तुरिष्ठबन्धुः त्वं सिन्धुजावाप्यैदीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूप गन्धर्वधामेश गदो विरुक्षै नादै समुद्वेजित सर्वलोकः भवद्विलोकावति गोपवाटीं प्रमर्त्य पाव पुनरापद त्वाम् दाक्ष्यार्भिधाङ्घ्रे तव दाक्ष एष चिक्षेप वक्षो भुवि नाम पातम् मृघोपधाघात कथां निशम्य स्वेनाभिषक्यं तदिदीव मोहात् प्रवञ्चयन्नस्य कुराञ्चलं ध्राक् अमुं च विक्षेपित दूरधूरम् सम्मूर्छितो विद्युदिमूर्छितेन क्रोधोष्मनाकादिदमातृदत्त्वाम् त्वं वाह दण्डे कृतिदैदीश्च वाह दण्डं न्यधातस्य मुखे तदानीम् मुखे तदानीम् तद्वृत्तिरुत्तश्वसनो कथासु शब्दो भवन्नप्यमैक्यमाघात् शब्दो भवन् अप्य ऐक्यम् आघात् अञ्ज् वार्तिकळ् सेन्दिरुक्कु आलम्भमात्रेण पशोऽसुराणां प्रसादघेनो नैवाश्वमेते कृते त्वया हर्ष वशात् सुरेन्द्र त्वां तुष्टवो केशव नामधेयम् कंसायते शौरिसुदत्वमुक्त्वा तं तत्त्वधोक्तं प्रतिरुत्यवाच प्राप्तेन केशे शपनावसाने श्रीनारदेन त्वमभिष्टधोभूः कदा विगोभै सह काननान्ते निलायन क्रीडनलोलुपं त्वाम् मयात्मजप्राभदुरन्तमायो व्योमोपितो व्योमचरो भरोति स चोरपालायितवल्लवेषु चोरायितो गोवशिशोन्वशुं च गुहासु कृत्वा पितते शिलाभिः
त्वया च भूत्वा परिमर्तिदोऽभूत् एवं विदैश्चाद्भुतकेलिभेदै आनन्दमूर्छा मथुलां व्रजस्य व्रजस्य पते पते नूधनयन्न सीमम् परात्मरूपिन् पवनेशपायाः पदे पदे नूतनयन्न सीमम् परात्मरूपिन् पवनेशपायाः श्रीहरे नमः।